राम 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 सर्वेभ्यः स्वागतम। वेलकम टू क्लास 42 ऑफ लर्निंग टू चैंट श्रीमन्नारायणीयम्। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। श्रीकान्तो मातुलो यस्य जननी सर्वमङ्गला, जनकः शङ्करो देवः तं वन्दे कुञ्जराननं। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं, राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। We will start with revision from 22nd दशकम्। अथ द्वाविंशतितमं दशकम्। अजामिलो नाम महीसुरः पुरा, चरन् विभो धर्मपथान् गृहाश्रमी। गुरोर्गिराकाननमेत्य दृष्टवान्, सुधृष्टशीलाङ्कुलटां मदाकुलाम्। स्वतः प्रशान्तोऽपि तदा हृताशयः, स्वधर्ममुत्सृज्य तया समारमन्। अधर्मकारी दशमी भवन् पुनः, दधौ भवन्नामयुते सुते रतिम्। समृत्युकाले यमराज किङ्करान्, भयङ्करान् स्त्रीनभिलक्षयन् धिया। पुरा मनात्वत्स्मृति वासनाबलात्, जुहावनारायणनामकं सुतम्। दुराशयस्यापि तदा त्वनिर्गतत्वदीयनामाक्षरमात्रवैभवात्, पुरोऽभिवेतुर्भवदीयपार्षदाः, चतुर्भुजाः पीतपटा मनोरमाः। अमुञ्च सम्पाश्य विकर्षतो भटान्, विमुञ्चतेत्यारुरुधुर्बलादमी। निवारितास्ते च भवच्चनैः सदा, तदीयपापन्निखिलं व्यवेदयन्। भवन्तु पापानि कथन्तु निष्कृते, कृते विभो दण्डनमस्ति पण्डिताः। न निष्कृतिः किं विदिता भवादृशाम्, इति प्रभो त्वत्पुरुषा बभाषिरे। हाँ, ओके। रघुनन्दनण्ण। श्रुतिस्मृतिभ्यां विहिता व्रतादयः, पुनन्ति पापं न लुनन्ति वासनाम्। अनन्तसेवातु निकृन्तति त्वयि, इति प्रभो त्वत्पुरुषा बभाषिरे। अनेन भो जन्म सहस्रकोटिभिः, कृतेषु पापेष्वपि निष्कृतिः कृता। यदग्रहीन्नाम भयाकुलो हरेः, इति प्रभो त्वत्पुरुषा बभाषिरे। नृणाम बुद्ध्यापि मुकुन्द कीर्तनम्, दहत्यघौघान् महिमास्य तादृशः। यथाग्निरेधांसि यथौषधं गदान्, इति प्रभो त्वत्पुरुषा बभाषिरे। इतीरितैर्याम्यभटैरपाश्रिते, भवद्भटानां च गणे तिरोहिते। भवत्स्मृतिं कञ्चन कालमाचरन्, भवत्पदं प्रापि भवद्भटैरसौ। स्वकिङ्करा वेदन शङ्कितो यमः,
त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्या न शिशिक्षदुच्चकैः सदेव वातालयनाथ पाहि माम्। इति श्रीमन्नारायणीये अजामिलोपाख्यानं नाम 22तमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। Good. Arjun, first 4 shlokas. 23rd dashkam. प्राचेतसस्तु भगवन्नपरो हि दक्षः त्वत्सेवनं व्यधितसर्गविवृद्धिकामः आविर्बभूविथ तदा लसदष्टबाहुः तस्मै वरं ददिथ ताञ्च वधूमसिक्नीम् तस्यात्मजास्त्वयुतमीश पुनः सहस्रम् श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वा समृषये समुमोच शापाम् Shapam. नैकत्र वा समृषये समुमोच शापम् भक्तोत्तमस्त्वृषिरनुग्रहमेव मेने षष्ट्या ततो दुहितृभिः सृजतः कुलौघान् दौहित्रसूनुरथ तस्य स विश्वरूपः त्वत्स्तोत्रवर्मितमजापयदिन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसः प्रभावात् लब्ध्वैकपुत्रमथ तत्र हते सपात्नी सङ्घैर् It is not sapatni. Repeat. Labdvaika. लब्ध्वैकपुत्रमथ तत्र हते सपत्नी सङ्घैरमुह्यदवशस्तव माययासौ. Very good. We'll move on to shloka 5, the new shloka today. Spurti, repeat after. Tam नारदस्तो सममङ्गिरसा दयालुः सम्प्राप्य तावदुपदर्श्य सुतस्य जीवम् कस्यास्मि पुत्रः इति तस्य गिराविमोहम् त्यक्त्वा त्वदर्चन विधौ नृपतिम् न्ययुङ्क्त तन्नारदस्तो सममङ्गिरसा दयालुः
सम्प्राप्य तावत् उपदर्श्य सुतस्य जीवम् कस्यास्मि पुत्र इति तस्य गिरा विमोहम् त्यक्त्वा त्वदर्चन विधौ नृपतिन्ययुङ्क्त तन्नारदस्तु समम् अंगिरसादयालुः तन्नारदस्तु सममङ्गिरसादयालुः सम्प्राप्य तावदुपदर्श्य सुतस्य जीवम् सम्प्राप्य तावदुपदर्श्य सुतस्य जीवम् कस्यास्मि पुत्र इति तस्य गिरा विमोहम् कस्यास्मि पुत्र इति तस्य गिरा विमोहम् त्यक्त्वा त्वदर्चन विधौ नृपतिन्ययुङ्क्त त्यक्त्वा त्वदर्चन विधौ नृपतिन्ययुङ्क्त तन्नारदस्तु सममङ्गिरसादयालुः सम्प्राप्य तावदुपदर्श्य सुतस्य जीवम् कस्यास्मि पुत्र इति तस्य गिरा विमोहम् त्यक्त्वा त्वदर्चन विधौ नृपतिन्ययुङ्क्त श्लोका 6 रघुनन्दनः स्तोत्रञ्च मन्त्रमपि नारदतः अथ लब्ध्वा तोषाय
तोषाय शेषवपुषः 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 ननु ते तपस्यन् ननु ते तपस्यन् ननु ते तपस्यन् विद्याधर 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 अधिपतिताम् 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 स हि सप्तरात्रे स हि सप्तरात्रे स हि सप्तरात्रे लब्ध्वापि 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 अकुण्ठमतिः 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 अन्वभजत् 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 भवन्तम् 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 स्तोत्रम् च मन्त्रमपि स्तोत्रं च मन्त्रमपि स्तोत्रं च मन्त्रमपि नारदतोऽथ लब्ध्वा नारदतोऽथ लब्ध्वा नारदतोऽथ लब्ध्वा तोषाय शेषवपुषः तोषाय शेषवपुषः तोषाय शेषवपुषः ननु ते तपस्यन् ननु ते तपस्यन् ननु ते तपस्यन् विद्याधराधिपतिताम् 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 स हि सप्तरात्रे स हि सप्तरात्रे स हि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिः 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 अन्वभजद्भवन्तम् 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 स्तोत्रम् च मन्त्रमपि स्तोत्रं च मन्त्रमपि स्तोत्रं च मन्त्रमपि नारदतोऽथ लब्ध्वा नारदतोऽथ लब्ध्वा नारदतोऽथ लब्ध्वा स्तोत्रम् च मन्त्रमपि नारदतोऽथ लब्ध्वा स्तोत्रं च मन्त्रमपि नारदतोऽथ लब्ध्वा स्तोत्रं च मन्त्रमपि नारदतोऽथ लब्ध्वा तोषाय शेषवपुषः तोषाय शेषवपुषः तोषाय शेषवपुषः ननु ते तपस्यन् ननु ते तपस्यन् ननु ते तपस्यन् तोषाय शेषवपुषो ननु ते तपस्यन् तोषाय शेषवपुषो ननु ते तपस्यन् तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतिताम् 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 स हि सप्तरात्रे स हि सप्तरात्रे स हि सप्तरात्रे विद्याधराधिपतिताम् स हि सप्तरात्रे विद्याधराधिपतिताम् स हि सप्तरात्रे विद्याधराधिपतिताम् स हि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिः लब्ध्वाप्यकुण्ठमतिः
लब्ध्वाप्यकुण्ठमतिः अन्वभजद्भवन्तम् अन्वभजद्भवन्तम् लब्ध्वाप्यकुण्ठमतिरन्वभजद्भवन्तम् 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 स्तोत्रम् च मन्त्रमपि नारदतोऽथ लब्ध्वा स्तोत्रम् च मन्त्रमपि नारदतोऽथ लब्ध्वा तोषाय शेषवपुषो ननुते तपस्यन् विद्याधराधिपतितां स हि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन्वभजद्भवन्तम्. Good. Arjun. तस्मै मृणाल तस्मै मृणाल तस्मै मृणाल धवलेन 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 सहस्रशीर्ष्णा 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 रूपेण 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 बद्धनुति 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 सिद्धगणावृतेन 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 प्रादुर्भवन् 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 अचिरतः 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 नुतिभिः प्रसन्नः नुतिभिः प्रसन्नः नुतिभिः प्रसन्नः दत्त्वा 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 आत्मतत्त्वम् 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 अनुगृह्य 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 तिरोदधाथ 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 तस्मै मृणालधवलेन तस्मै मृणालधवलेन तस्मै मृणालधवलेन सहस्रशीर्ष्णा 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 रूपेण बद्धनुति रूपेण बद्धनुति रूपेण बद्धनुति सिद्धगणावृतेन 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 प्रादुर्भवन्नचिरतः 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 नुतिभिः प्रसन्नः नुतिभिः प्रसन्नः नुतिभिः प्रसन्नः दत्त्वात्मतत्त्वम् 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 दत्त्वा आत्मतत्त्वं दत्त्वात्मतत्त्वम् दत्त्वात्मतत्त्वम् दत्त्वात्मतत्त्वम्. Don't get confused by the two avagrahas in between those. Yes, it's just dattvatmatattvam. दत्त्वात्मतत्त्वम् दत्त्वात्मतत्त्वम्. अनुगृह्य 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 तिरोदधाथ
तिरोदधाथ तिरोदधाथ तिरोदधात तिरोदधाथ तस्मै मृणालधवलेन तस्मै मृणालधवलेन तस्मै मृणालधवलेन सहस्रशीर्ष्णा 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 तस्मै मृणालधवलेन सहस्रशीर्ष्णा तस्मै मृणालधवलेन सहस्रशीर्ष्णा तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुति रूपेण बद्धनुति रूपेण बद्धनु सिद्धगणावृतेन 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 रूपेण बद्धनुति सिद्धगणावृतेन रूपेण बद्धनुति सिद्धगणावृतेन रूपेण बद्धनुति सिद्धगणावृतेन प्रादुर्भवन्न चिरतः प्रादुर्भवन्न चिरतः प्रादुर्भवन्न चिरतः नुतिभिः प्रसन्नः नुतिभिः प्रसन्नः नुतिभिः प्रसन्नः प्रादुर्भवन्न चिरतो नुतिभिः प्रसन्नः प्रादुर्भवन्न चिरतो नुतिभिः प्रसन्नः प्रादुर्भवन्न चिरतो नुतिभिः प्रसन्नः दत्त्वात्मतत्त्वम् दत्त्वात्मतत्त्वम् अनुगृह्य तिरोदधाथ अनुगृह्य तिरोदधाथ अनुगृह्य तिरोदधाथ दत्त्वात्मतत्त्वम् अनुगृह्य तिरोदधाथ दत्त्वात्मतत्त्वमनुगृह्य तिरोदधाथ दत्त्वात्मतत्त्वमनुगृह्य तिरोदधाथ तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुति सिद्धगणावृतेन प्रादुर्भवन्न चिरतो नुतिभिः प्रसन्नः दत्त्वात्मतत्त्वमनुगृह्य तिरोदधाथ Repeat only the last line. दत्त्वात्मतत्त्वमनुगृह्य तिरोदधाथ Very good. See, the last word here is nice, unique. It is in the sense it has the tavarga, the 4 letters of tavarga, ta, tha, da, dha, except the rakara, those 4. Very nice usage. That's all. Just brought it to notice. Similarly, in the previous shloka also you could see that from here, from naradato tha labdhva, you see ta, tha, da, dha. Just nice poetic alliterations. Anyway, shloka number 8, Spurti. Spurti. त्वद्भक्तमौलिः त्वद्भक्तमौलिः अथ सोऽपि च लक्षलक्षं वर्षाणि हर्षुलमनाः भुवनेषु कामम्
भुवनेषु कामम् भुवनेषु कामम् संगापयन् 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 गुणगणम् गुणगणं गुणगणं तव सुन्दरीभिः तव सुन्दरीभिः तव सुन्दरीभिः संगातिः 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 एकरहितः रेकरहितः रेक एकरहितः एकरहितः ललितं चचार ललितं चचार ललितं चचार त्वद्भक्तमौलिरथ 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 सोऽपि च लक्षलक्षम् सोऽपि च लक्षलक्षं सोऽपि च लक्षलक्षम् वर्षाणि हर्षुलमनाः वर्षाणि हर्षुलमनाः वर्षाणि हर्षुलमनाः भुवनेषु कामम् भुवनेषु कामम् भुवनेषु कामम् संगापयन् गुणगणम् संगापयन् गुणगणं संगापयन् गुणगणं तव सुन्दरीभिः तव सुन्दरीभिः तव सुन्दरीभिः संगातिरेकरहितः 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 ललितं चचार ललितं चचार ललितं चचार त्वद्भक्तमौलिरथ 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 सोऽपि च लक्षलक्षम् सोऽपि च लक्षलक्षं सोऽपि च लक्षलक्षम् त्वद्भक्तमौलिरथ सोऽपि च लक्षलक्षम् त्वद्भक्तमौलिरथ सोऽपि च लक्षलक्षम् त्वद्भक्तमौलिरथ सोऽपि च लक्षलक्षम् वर्षाणि हर्षुलमनाः वर्षाणि हर्षुलमनाः वर्षाणि हर्षुलमनाः भुवनेषु कामम् भुवनेषु कामम् भुवनेषु कामम् वर्षाणि हर्षुलमना भुवनेषु कामम् वर्षाणि हर्षुलमना भुवनेषु कामम् वर्षाणि हर्षुलमना भुवनेषु कामम् संगापयन् गुणगणम् संगापयन् गुणगणं संगापयन् गुणगणं तव सुन्दरीभिः तव सुन्दरीभिः तव सुन्दरीभिः संगापयन् गुणगणं तव सुन्दरीभिः संगापयन् गुणगणं तव सुन्दरीभिः संगापयन् गुणगणं तव सुन्दरीभिः संगातिरेकरहितः
सङ्गातिरेकरहितः सङ्गातिरेकरहितः ललितं चचार ललितं चचार ललितं चचार संगातिरेकरहितो ललितं चचार सङ्गातिरेकरहितो ललितं चचार सङ्गातिरेकरहितो ललितं चचार त्वद्भक्तमौलिरथसोऽपि च लक्षं वर्षाणि हर्षुलमना भुवनेषु कामम् सङ्गापयन् गुणगणं तव सुन्दरीभिः सङ्गातिरेकरहितो ललितं चचार Good. Next. Raghunathan. अत्यंत संग अत्यंत संग विलयाय विलयाय भवत्प्रणुन्नः भवत्प्रणुन्नः नूनं सह रूप्यगिरिमाप्य रूप्यगिरिमाप्य महत्समाजे निश्शङ्कम् अंककृत वल्लभम् अंगजारिम् तं शङ्करम् परिहसन् उमयाभिषेपे अत्यंत संगविलयाय भवत्प्रणुन्नः नूनं सरूप्यगिरिम् आप्यमहत्समाजे निश्शङ्कम् अंककृतवल्लभम् अंगजारिम् तं शङ्करं परिहसन् उमयाभिषेपे अत्यंत संगविलयाय भवत्प्रणुन्नः अत्यंत संगविलयाय भवत्प्रणुन्नः
अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं सरूप्य गिरिं नूनं सरूप्य गिरिं नूनं सरूप्य गिरिम् आप्यमहत्समाजे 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 नूनं सरूप्य गिरिमाप्यमहत्समाजे नूनं सरूप्य गिरिमाप्यमहत्समाजे नूनं सरूप्य गिरिमाप्यमहत्समाजे निःशङ्कमङ्ककृत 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 वल्लभमङ्गजारिम् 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 निःशङ्कमङ्ककृत वल्लभमङ्गजारिम् निःशङ्कमङ्ककृतवल्लभमङ्गजारिम् निःशङ्कमङ्ककृतवल्लभमङ्गजारिम् तं शङ्करं परिहसन् तं शङ्करं परिहसन् तं शङ्करं परिहसन् उमयाभिषेपे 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 तं शङ्करं परिहसन्नुमयाभिषेपे तं शङ्करं परिहसन्नुमयाभिषेपे तं शङ्करं परिहसन्नुमयाभिषेपे अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं सरूप्य गिरिमाप्यमहत्समाजे निःशङ्कमङ्ककृतवल्लभमङ्गजारिम् तं शङ्करं परिहसन्नुमयाभिषेपे नेक्स्ट अर्जुन अर्जुन Arjuna, are you here? We can't hear you. Okay, then Spurti. निस्सम्भ्रमः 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 त्वयं त्वयं त्वयम् अयाचित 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 शापमोक्षः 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 वृत्रासुरत्वम् वृत्रासुरत्वं वृत्रासुरत्वम् उपगम्य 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 सुरेन्द्रयोधी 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 भक्त्या हत्या हत्या आत्मतत्त्वकथनैः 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 समरे विचित्रम् समरे विचित्रम् समरे विचित्रम् शत्रोरपि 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 भ्रममपास्य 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 गतः पदन्ते गतः पदन्ते गतः पदन्ते
निस्सम्भ्रमस्त्वयम् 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 अयाचितशापमोक्षः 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 वृत्रासुरत्वम् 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 उपगम्य सुरेन्द्रयोधी उपगम्य सुरेन्द्रयोधी उपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्व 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 कथनैः समरे विचित्रम् कथनैः समरे विचित्रम् कथनैः समरे विचित्रम् शत्रोरपि भ्रमम् शत्रोरपि भ्रमम् शत्रोरपि भ्रमम् अपास्य गतः पदन्ते अपास्य गतः पदन्ते अपास्य गतः पदन्ते निस्सम्भ्रमस्त्वयम् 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 अयाचितशापमोक्षः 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 निस्सम्भ्रमस्त्वयमयाचितशापमोक्षः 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 वृत्रासुरत्वमुपगम्य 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 सुरेन्द्रयोधी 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 वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः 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 समरे विचित्रम् समरे विचित्रम् समरे विचित्रम् भक्त्यात्मतत्त्वकथनैः समरे विचित्रम् भक्त्यात्मतत्त्वकथनैः समरे विचित्रम् भक्त्यात्मतत्त्वकथनैः समरे विचित्रम् शत्रोरपि भ्रममपास्य शत्रोरपि भ्रममपास्य शत्रोरपि भ्रममपास्य गतः पदन्ते गतः पदन्ते गतः पदन्ते शत्रोरपि भ्रममपास्य गतः पदन्ते शत्रोरपि भ्रममपास्य गतः पदन्ते शत्रोरपि भ्रममपास्य गतः पदन्ते निस्सम्भ्रमस्त्वयमयाचितशापमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रम् शत्रोरपि भ्रममपास्य गतः पदन्ते. Good. We move on to 11. Arjun, is your audio, is it working now? If Arjun is not working, Raghunandan.
Hello. Arjun, yes. Ram Ram. Yeah. Yes, Ram Ram. I can hear you. Your camera is not. Anyway, we'll come. Tvatsevanena. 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 Ditihi. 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 Indravadha. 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 Udyatapi. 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 Tan pratyuta. Tan pratyuta. Tan pratyuta. Indra suhridaha. Indrasuhridaha. Indrasuhridaha. Maruto bhilebhe. Maruto bhilebhe. Maruto bhilebhe. Dushtashayepi. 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 Shubhadaiva. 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 Bhavannisheva. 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 Tattadrishaha. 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 Tvamavamam. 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 Pavanalayesha. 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 Tvatsevanena. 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 Ditirindra. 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 Vadhodyatapi. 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 Tan pratyuta. Tan pratyuta. Tan pratyuta. Indra suhridaha. Indrasuhridaha. Indrasuhridaha. Tan pratyutendra suhridaha. Tan pratyutendrasuhridaha. Tan pratyutendrasuhridaha. Maruto bhilebhe. Maruto bhilebhe. Maruto bhilebhe. Dushtashayepi. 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 Shubhadaiva bhavannisheva. Shubhadaiva bhavannisheva. Shubhadaiva bhavannisheva. Tattadrishastvamava. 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 Mam pavanalayesha. Mam pavanalayesha. Mam pavanalayesha. Tvatsevanena ditihi. Tvatsevanena ditihi. Tvatsevanena ditihi. Indravadhodyatapi. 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 Tvatsevanena ditirindravadhodyatapi. Tvatsevanena ditirindravadhodyatapi. Tvatsevanena ditirindravadhodyatapi. Tan pratyutendra suhridaha. Tan pratyutendrasuhridaha. Tan pratyutendrasuhridaha. Maruto bhilebhe. Maruto bhilebhe. Maruto bhilebhe. Tan pratyutendra suhrido maruto bhilebhe.
तान् प्रत्युतेन्द्रसुहृदो मरुतोऽभिलेभे तान् प्रत्युतेन्द्रसुहृदो मरुतोऽभिलेभे दुष्टाशयेऽपि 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 शुभदैव भवन्निषेवा शुभदैव भवन्निषेवा शुभदैव भवन्निषेवा दुष्टाशयेऽपि शुभदैव भवन्निषेवा दुष्टाशयेऽपि शुभदैव भवन्निषेवा दुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्त्वमव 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 मां पवनालयेश मां पवनालयेश मां पवनालयेश तत्तादृशस्त्वमव मां पवनालयेश तत्तादृशस्त्वमव मां पवनालयेश तत्तादृशस्त्वमव मां पवनालयेश त्वत्सेवनेन दितिरिन्द्रवधोद्यतापि तान् प्रत्युतेन्द्रसुहृदो मरुतोऽभिलेभे दुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशास्त्वमव मां पवनालयेश Repeat the last line. तत्तादृशस्त्वमव मां पवनालयेश इति श्रीमन्नारायणीये इति श्रीमन्नारायणीये दक्षचरितं तथा दक्षचरितं तथा चित्रकेतूपाख्यानम् चित्रकेतूपाख्यानम् Again here the namam has come by mistake, like astashakam, it is just nam, that's all. Cheti चेति त्रयोविंशतितमं दशकं समाप्तम् इति श्रीमन्नारायणीये दक्षचरितं तथा चित्रकेतूपाख्यानं चेति त्रयोविंशतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते. Very good. Now, before reciting the whole Dashaka once, just one small announcement. I just show you on YouTube, there is a particular way you can recite. I'll just one second. So the Dashakam, the classes that are there and Dashakams that have been uploaded, if you see, you can use it in multiple speeds. I don't know, ma'am. Some of you might know the YouTube feature, where if at all if you think my recitation is fast, you want to make it slower, or assume you have already revised it multiple times and you want to listen to it faster. So you don't want I have recited slow or something. Then what you can do is there is an option here in settings. If you go, you see playback speed is there. There are multiple playback speeds. So if you put it at 0.5 or 0.75, it will be very slow. Same thing if you put it at 1.25, 1.5, you can play it faster. So if you want to listen to it very slowly, then put it at a lower speed. If you want to listen to it faster, you can use it at a higher speed. In the same way, there is one very important thing in the Dashakam 13. In
I think the third shloka, sorry, not 13, sorry, 15, Dashakam 15, Dashakam 15, here, second shloka, Dashakam 15, second shloka, all of you will know. Prakriti mahada hankarascha matrascha bhutanyapi hridapi dashakshi purushah panchavimshaha iti vidita vibhago muchyate sau prakritya is how I have taught, and I have recited the same way there. It is actually muchyate sau prakrityaha. I have been forgetting to tell this correction. Third line at the end there is a visarga when we stop there. Prakritya muchyate sau is one part, I think. Prakrityaha is better. Prakrityaha, from Prakriti he is released. Muchyate sau prakrityaha is a better part. So that is one of the corrections that I wanted to make. Hopefully many of you have memorized it also, this particular Dashakam particularly. Prakrityaha is a better part. Maybe Prakritya also we can make a meaning. It is, I won't say it is completely wrong. That is how I had also memorized it. Muchyate sau Prakritya, but Prakrityaha is more apt to that position. Now I will recite this whole Dashakam and then we will take questions. Atha त्रयोविंशतितमं दशकम् प्राचेतसस्तु भगवन् अपरो हि दक्षः त्वत्सेवनं व्यधितसर्गविवृद्धिकामः आविर्बभूविथ तदा लसदष्टबाहुः तस्मै वरन्ददिथ ताञ्च वधूमसिक्नीम् तस्यात्मजास्त्वयुतमीश पुनः सहस्रम् श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये समुमोच शापम् भक्तोत्तमस्त्वृषिरनुग्रहमेव मेने षष्ट्या ततो दुहितृभिः सृजतः कुलौघान् दौहित्रसूनुरथ तस्य स विश्वरूपः त्वत्स्तोत्रवर्मितमजापयदिन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसः प्रभावात् लब्ध्वैकपुत्रमथ तत्र हते सपत्नी सङ्घैरमुह्यदवशस्तव माययासौ तन्नारदस्तु सममङ्गिरसादयालुः सम्प्राप्य तावदुपदर्श्य सुतस्य जीवम् कस्यास्मि पुत्र इति तस्य गिरा विमोहम् त्यक्त्वा त्वदर्चन विधौ नृपतिन्ययुङ्क्त स्तोत्रं च मन्त्रमपि नारदतोऽथ लब्ध्वा तोषाय शेषवपुषो ननुते तपस्यन् विद्याधराधिपतितां स हि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन्वभजद्भवन्तम् तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुति सिद्धगणावृतेन प्रादुर्भवन्न चिरतो नुतिभिः प्रसन्नः दत्त्वात्मतत्त्वमनुगृह्य तिरोदधाथ त्वद्भक्तमौलिरथसोऽपि च लक्षलक्षम् वर्षाणि हर्षुलमना भुवनेषु कामम् सङ्गापयन् गुणगणं तव सुन्दरीभिः सङ्गातिरेकरहितो ललितं चचार अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं सरूप्य गिरिमप्यमहत्समाजे
निःशङ्कमङ्ककृतवल्लभमङ्गजारिं तं शङ्करं परिहसन्नुमयाभिषेपे निःसम्भ्रमस्त्वयमयाचितशापमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रम् शत्रोरपि भ्रममपास्य गतः पदन्ते त्वत्सेवनेन दितिरिन्द्रवधोद्यतापि तान् प्रत्युतेन्द्रसुहृदो मरुतोऽभिलेभे दुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्त्वमवमां पवनालयेश इति श्रीमन्नारायणीये दक्षचरितं तथा चित्रकेतूपाख्यानं चेति त्रयोविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन् नमस्ते. Next week we will be beginning Prahlada Charitram, so all of you can attend. You can tell others also if you know in the groups or whatever you are associated with. And the next 24th and 25th are Prahlada Charita Narasimhavatara. Those who want to learn that specifically with bhakti can attend more intensely. Now we will take some questions. We will not have a student recitation today. We'll take only questions. I'll just put all the hands down. I put all the hands down. Now you can raise your hands for questions. Vijay Lakshmi Partha Sarathi, then Shubha Ganesh. Namaste, sir. Namaste. Can you hear me? Yeah. In the ninth shloka, in the second line, it's given as Raupya Girimapya. Both are both are fine. Raupya Girim, we'll stick to. Okay, thank you. Shubha Ganesh, then Jyotishanai. Shubha Ganesh. Shubha Ganesh, you just have to unmute yourself. Yourself muted. Okay, Jyotishanai. Okay, Shubha Ganesh. Namaste, sir. Namaste. I have joined today, so I seek your blessings to recite Narayan name properly. Yes, Lord Guru Ayyappan shall guide all of us. Yes, no problem. Thank you. Welcome, welcome to the class. Jyotishanai. Welcome. Good morning, Guruji. Ram Ram. Ram. Yeah. Good evening. Yeah. I've heard the recording, but I need your help. In Dashakam 23, sloka number 4, the third line, the third and the fourth line, one has to join together. But I tried it, and after Labdvaika Putra Matha, can you take a small pause there? After the you can Putra take a Matha. pause after any word. Wherever there is a space in the shloka, you can always take a pause. So if you want, you can even take a pause at Labdvaika Putra Matha Tatra Hate Sapatni Sambhira Mukhyadavastava Mayaya. So yeah, because I tried from Labdvaik till the Shasta, and that was difficult. So I took a pause bit after the Matha. So even after Tatra Hate, so Sapatni Sanghaira Muhyadava Shastva, that has to come together, right? Yes, correct. That has to come together. Okay, okay, then it's possible. Yeah. Thank you very much, Guruji. Thank you. Thank you. As you keep practicing, you will get more used and you will be able to hold your breath. The point is there are multiple Mahapranas also. So you'll be using more breath in that part. It will come slowly. Then Panchantam Swaminathan, then Adarsh. Namaskar, sir. Namaste. Yeah, you said something about that. I think it's 12, Dashaka 12 or 13, the Priyaha something. Can you go to that line? 15th Dashakam. Yes. Yeah. If you add a Visarga, does it become like a Kridanta or what's the exact? No, I didn't get your question. If you add Visarga? Can you go back to that line if you don't mind?
line Yes, where one it is things. here it is on. Yes. Prakrityaha, right? Prakritya, Prakrityaha. So, Yes. right? If you add a Prakrityaha, does it become like a Kradanta form? Prakritya, Prakrityaha. Because he said the meaning is the change. We add Vidarbha. Prakritya is Tritiya Vibhakti. Prakrityaha is Panchami Vibhakti. That's all. So for Panchami, if you use from Prakriti, he is released. That makes more sense than Prakritya Muchyate, which we'll have to make a meaning in a little different manner, but Prakrityaha works better. That's all. Yeah, beautiful. Thank you very much. Appreciate it. Yes, Adarsh. And then Sukanya. Namaste. Sir, can Namaste. you open 23.4? Yeah, here Muhya, Ayano. So in fourth line, Ra Muhya. Muhya. Yes. But Yes. in some words it is like we'll write Brahma, but it's like Brahma. Or for example, Yes, I understood your doubt. That is only for Makara, Nakara, and Nakara, the three letters. So Na, and Ma. Only for them, the special rule is when the Hakara, Ardha, Hakara comes before one of them, you pronounce the complete Hakara after them. Vanhihi, Brahmanaha, Brahma, things like that. Grinhati. For Nakara also there is one more. Anha, things like that. For everything else, as it is written in the script, that's how you have to pronounce. Muhyate. Many other places we can see. So Hakara, if it comes before, we have to pronounce Hakara only before, as usual pronunciation. Only for those three letters, there's a special rule in Vedic pronunciation that we pronounce it after that. But according to Vyakarana, there also, if you pronounce it as Brahma or Brahmana, there is no problem. But that is not how we traditionally go with it. So we will stick to the traditional and Vedic pronunciation here. That's all. Sir, but if it is the case, then why we'll write differently? If it is that's what, that is a Vedic rule, how it has to be pronounced. You should not confuse it. Why are we writing like this? That is how it is written. That the word is actually Brahmana only or Brahma only. But the pronunciation Vedic Chandas rule is like that. That's how it has to be pronounced. That's all. Thank you. Sukanya, then Gayatri Vishwanath. Today is my first class. Your voice is very, very low. Can you hear me now? Better, yes. Yeah. So today is my first class, and I got an email yesterday which said like there is some test which is postponed or something. So do we need to memorize all this? That is an option. That is an optional test. So those that's a test for Dashakam 16 to 20. Those who are registered. It was going on. The test was going on from Tuesday, but only today we couldn't conduct the test for the last 6 people who had registered. So that has been postponed to Wednesday. That's all. No worries about that. The next test that comes up, you will know what the test is all about, and you can memorize. My question is, can we see the book and recite, or do we have to memorize and without seeing? That is a memorization test where you have to memorize and recite. Book reading test separately I have announced that will come after 25 Dashakams. Okay. I can see the book and read. I think for my age it will be really tough to memorize. Okay, sure. That's also a question. Thank you. Yeah, no problem. Ram. Gayatri Vishwanath. Ram, sir. Ram. Sir, when we are having this Narayaniam Parayanam, do we have to mention the Dashakam number and compulsory, and then whether we have to end that like Iti Sriman Narayaniyam, the whole that end of the sloka also? Through, we do not tell Iti Sriman Narayaniya. We just finish it. We say Narayana Akila Guru Bhagavan Namaste and go on to the next Dashakam. That is the okay. So when we are having the when we will be having a Parayanam test from 1 to 25. Do we need to mention these two, the beginning and the end? Because it is there in the script and I have taught, so I might ask. And anyway, it is Parayanam, so you'll be seeing and reading. It is not like you have to remember anything. Okay, fine. Yeah. Okay. We might ask. Yes. Okay, thank you. Sir, sorry for disturbing. One more. It's
Sorry, sir. Sorry for disturbing. It's Jivha only, no? Jihava. Jihva. Yes, there is also hakara first. Jihva. Okay, thank you, sir. I think that's with the questions today. There are some typed out questions. I'll just take some of them. That Raupya was one. Surendra Yodhi we saw. It is not Yogi, it is Yodhi. Whatever was on the screen is correct. It is Yodhi. Vritrasura is fighting against Indra, so it's Surendra Yodhi is correct. And okay, I think everything else is fine. There are no other questions that are unanswered. Okay. Sarvebhya Ram Ram Ram. Next week we will meet with Prahlad Charitra. Shubhara.